नमः कदलीफले अवसरणैवेद्य सहित यथाशक्ति ताम्बूलं समर्पयामि। ओम हिरण्यभाद्रं मदाभोन्नं ददाति मधव्योऽसानीति एकदा ब्रह्मणः उपहरति एकदे वैशवानायुस्तेजो ददाति। बोल गजानन भगवान की जय। ఆ పుష్పాలు అక్కడ వేయండి, అక్కడ గణపతి దగ్గర పుష్పాలు వేసి एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। महागणाधिपतये नमः। तो पादारविन्दयोः वेदोक्तसुवर्णदिव्य मन्त्रपुष्पाञ्जलिं समर्पयामि। सर्व अपराध नमस्कारान् समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणनायका यत्पूजितं मया देव परिपूर्णं तदस्तु मे। अनया ध्यानवाहनाजोड भगवान् श्री महागणाधीश्वर अर्पणमस्तु। बोल गजानन भगवान की जय। सर हेळिಕೊಳ್ಳಿ सर। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा। लक्ष्मी प्रदाता विघ्न अधिपतिं गणपतिं भजामि। सूर्य देव नमस्कारः संकल्पं सिद्धये अहं भजामि भजामि। पूर्वचरिता एवं गुणा विशेषेण विशिष्टायां श्री गोविंद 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 अद्य श्री भगवतः महापुरुषस्य विष्णुवराज्ञया प्रवर्तमानस्य आद्य ब्रह्मणाः द्वितीयप्रहार्थे श्रीहरिश्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे श्रीकृष्णा गोदावरीमध्यप्रदेशे स्वामी सन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमानेन प्रभवाति संवत्सराणां मध्ये स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ अधिकज्येष्ठमासे शुक्लपक्षे पंचम्यां वासरः वासरस्तु। अद्य भौमवासरयुक्तायां शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य अकार उकारमकार स्वरूपस्य लक्ष्मीनारायणस्वामी देवता अनुग्रह प्रीत्यर्थं यजमानस्य गोत्रोद्भवस्य चरकरूलगोत्रोद्भवस्यायाहं वेङ्कटनारायणकोनण्टिनामधैष्यायां धर्मपत्न्याः निशा वेङ्कटनामधैष्यायां कोनण्टिनामधैष्यायां काशी वेङ्कटनामधैष्यायां सिद्धार्थ वेङ्कटनामधैष्यायां नक्यनारायणम्मा नाम्याः एतेषां सम्पूर्ण समस्त सा कुटुम्बानां क्षेमस्थैर्य विजय वीर्य अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्या कुलिबाबजी नाम्या निशा नाम्या सुकुटुम्बश्चाद्दर्दबलिबलोश्च चिरञ्जीवी नाम्या दर्दोबलिबलगोत्रोश्च भुवन् कल्याण नाम्या सुकुटुम्बश्च सपरिवारश्च च। అందరూ కూడా వెనక్కి వచ్చేయండి, ఇంకెనకండి. एतेषां समस्त सा कुटुम्बानां सह परिवाराणां क्षेमस्थैर्य विजय वीर्य अभय आयुः ऐश्वर्याभिवृद्ध्यर्थं పైకి వచ్చేయండి సార్, సమయం అవుతుంది వచ్చేయండి. చిరంజీవి గారు ఆటోమేటిక్ వెనక్కి జరగమని చెప్తాడు, ముందే జరిగితే మనం బాగుంటుంది. ఓకే, ఇంకనే జరిగింది కండువులు జరిపి ఇంకెన్ని జరపనా. మీరు వచ్చేది గుడ్ షార్ట్ టైం చాలా పెద్ద టైం. వెంకటేశ్వర ఆరాధన
नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवजुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् ಬರಲಿ ಎಲ್ಲ ಮಾಡ್ಬೋದಾ ಅರ್ಚನೆ ತಾನೆ ಸರಿ ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ ಶ್ರೀ ವೆಂಕಟೇಶಾಯ ನಮಃ ಓಂ ಶ್ರೀನಿವಾಸಾಯ ನಮಃ ಓಂ ಲಕ್ಷ್ಮೀಪತಯೇ ನಮಃ ಓಂ ಅನಾಮಜಾಯ ನಮಃ ಓಂ ಅಮೃತಾಂಶಾಯ ನಮಃ ಓಂ ಜಗದ್ವಂದ್ಯಾಯ ನಮಃ ಓಂ ಗೋವಿಂದಾಯ ನಮಃ ಓಂ ಶಾಶ್ವತಾಯ ನಮಃ ಓಂ ಪ್ರಭವೇ ನಮಃ ಓಂ ಶೇಷಾದ್ರಿಲಯಾಯ ನಮಃ ಓಂ ದೇವಾಯ ನಮಃ ಓಂ ಕೇಶವಾಯ ನಮಃ ಓಂ ಮಧುಸೂದನಾಯ ನಮಃ ಓಂ ಅಮೃತಾಯ ನಮಃ ಓಂ ಮಾಧವಾಯ ನಮಃ ಓಂ ಶ್ರೀಕೃಷ್ಣಾಯ ನಮಃ ಓಂ ಶ್ರೀಹರಜೇ ನಮಃ ಓಂ ಜ್ಞಾನಪಂಜರಾಯ ನಮಃ ಓಂ ಶ್ರೀವತ್ಸವಕ್ಷಸೇ ನಮಃ ಓಂ ಸರ್ವೇಶಾಯ ನಮಃ ಓಂ ಗೋಪಾಲಾಯ ನಮಃ ಓಂ ಪುರುಷೋತ್ತಮಾಯ ನಮಃ ಓಂ गोपीश्वराय नमः ओं परञ्ज्योतिषे नमः ओं वैकुण्ठपतये नमः ओं अव्ययाय नमः ओं सुधातरवे नमः ओं यादवेन्द्राय नमः ओं नित्ययौवनरूपपते नमः ओं चतुर्वेदात्मकाय नमः ओं विष्णवे नमः ओं अच्युताय नमः ओं पद्मिनीप्रियाय नमः ओं धरापतये नमः ओं सुरपतये नमः ओं निर्मलाय नमः ओं देवपूजिताय नमः ओं चतुर्भुजाय नमः ओं त्रिधाम्ने नमः ओं त्रिगुणाश्रजाय नमः ओं निर्विकल्पाय नमः ओं निष्कलङ्काय नमः ओं निरान्तकाय नमः ओं निरञ्जनाय नमः ओं निराभासाय नमः ओं सत्यतृप्ताय नमः ओं निरुपद्रवाय नमः ओं निर्गुणाय नमः ओं गदाधराय नमः ओं शार्ङ्गपाणये नमः ओं नन्दकने नमः ओं शङ्खधारकाय नमः ओं अनेकमूर्तये नमः ओं अव्यक्ताय नमः ओं कटिहस्ताय नमः ओं वरप्रदाय नमः ओं अनेकात्मने नमः ओं दीनबन्धवे नमः ओं आर्तलोकाभयप्रदाय नमः ओं आकाशराजवरदाय नमः ओं योगिहृत्पद्ममन्दिराय नमः ओं दामोदराय नमः ओं करुणाकराय नमः ओं जगत्पालाय नमः ओं पापघ्नाय नमः ओं भक्तवत्सलाय नमः ओं त्रिविक्रमाय नमः ओं शिंशुमाराय नमः ओं जटामकुटशोभिताय नमः ओं शङ्खमध्योल्लसन्मञ्जुकिङ्किण्याध्यगरण्डकाय नमः ओं नीलमेघश्यामतरवे नमः ओं बिल्वपत्रार्चनप्रियाय नमः ओं जगद्व्यापिने नमः ओं जगत्कर्तरे नमः ओं जगत्साक्षिणे नमः ओं जगत्पतये नमः ओं चिन्तितार्थप्रदायकाय नमः ओं जिष्टवे नमः ओं दाशार्हाय नमः ओं दशरूपपते नमः ओं देवकीनन्दनाय नमः ओं शौरजे नमः ओं हजग्रीवाय नमः ओं कन्याश्रवणतारेज्याय नमः ओं पीताम्बरधराय नमः ओं अनघाय नमः ओं वनमालिने नमः ओं पद्मनाभाय नमः ओं मृगयासक्तमानसाय नमः ओं अश्वारूढाय नमः ओं खड्गधारणे नमः ओं धनार्जनसमुत्सुकाय नमः ओं लक्ष्मी नमः ओं नित्यपुष्टाजी नमः ओं मङ्गलप्रदाजी नमः ओं सर्वेश्वरजकारणाजी नमः धूपमाघ्रापजामि वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुरञ्जितः आघ्रेजः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां लक्ष्मीपद्मावती समेत वेङ्कटेशं दोर्वयं वयं दोर्वामः दिव्यपरिमलधूपमाग्रापयामि साक्षितप्रत्यक्षं दर्शयामि धूपदीपान्तां दर्पयामि यदा भगवतः नैवेद्यं निवेदयामि ओम ओम या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्वगुंहसाः फलं मनोरथफलं जीवपुत्रप्रवर्धनं यस्मात् तस्मात् शिवं मेच्छा अतः शान्तिं प्रयच्छ मे लक्ष्मी पद्मावती समेत वेंकटेश्वर स्वामिने नमः नारिकेल सहित विविध अमृतफलं निवेदयामि श्रियः कल्याणनिधये निधयेऽग्निनाम् श्रीकटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्
మంగళాశాసనపదేవదాచార్య పురోగమైః సర్వైశ్వపూర్వైరాజాయై తత్రుధాయాస్తు మంగళం మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సర్వభౌమాయ మంగళం ఏడుకొండలవాడ వెంకరమణ గోవింద లక్ష్మీ వెంకరమణ గోవింద గోవింద నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ మహాదేవే చ విద్మహే విష్ణుపత్నే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ శ్రీ మహావేంకటేశ్వర స్వామినే నమః తో పాదారవిందయో యదాశక్తి సువర్ణ దివ్య మంత్ర పుష్పాంజలిం సమర్పయామి సర్వ అపరాధ నమస్కారాన్ సమర్పయామి బొట్టి వస్తారు సార్ వాళ్ళు 8:51 క్లాప్ ఇవ్వాలి కదా నంబర్ వచ్చేయాలి ఇప్పుడే వచ్చేయాలి బొట్టు పెట్టండి సాయి గారు ఇంకొకండి సాయి గారు బొట్టు తీసుకో కెమెరాకి స్వాములందరూ కూడా వెనక్కి వచ్చేయండి స్వామి కొందరు వెనక్కి వచ్చేయండి అందరు వెనక్కి వచ్చేయండి అన్న నువ్వు కూడా వెళ్తున్నా